लीलाताई वानखेडे. हे पहिले शांती मंत्र म्हणायचा ना? हो हो. ताई व्हिडिओ ऑन करताय? हो. केला. हो घ्या ताई. गणपती बाप्पा मोरया. शांती मंत्र. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्रः स्थिरैर्यगोस्तुष्ट्वा वेशेम देवहितं यदायुः। ओम स्वस्ति न इंद्रो वृद्धश्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति. ओम शांति शांति शांति. ओम गणपते ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमशिष्यम् अवपश्चातात अवपुरस्तात अवोत्तरातात अवदक्षिणातात अवचोर्ध्वातात अवधरातात सर्वतो माम पाहि पाहि समन्तात् त्वं वाङ्मयं चिन्मयः त्वं नन्दमयं स्वयं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्त्वो जायते सर्वं जगदितं तत्त्वतिष्ठति सर्वं जगदितं त्वयि लयमस्यति सर्वं जगदितं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहातीतः त्वं कालयात्रितः त्वं मूलाधारस्थियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रं त्वम् इन्द्रं त्वम् अग्नि त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मर्भुवस्वरोम् गणादिपूर्वमुच्चार्य वर्णादिन तदनन्तरम् अनुस्वारम् परतरः अर्धन्दूलसितं तारेण रुद्धम् एतत्तत्त्वमनुस्वरूपं गकारं पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्च नित्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता साधिः शेषा गणेशविद्या गणकऋषिः निश्चद गायत्री छन्दः गणपतिर्देवता ओम गण गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् रक्तचवरदं हस्तेम्बिभ्राणं ताई वरची एक लाईन राहिली. हो ना एक दिसत नाही बहुतेक. एक मिनिट ताई. एकदन्तच्च चतुर्हस्तं पापशङ्कुशधारिणं रक्तं चन्द्र रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यते आविर्भूतसृष्ट्यार्द्रो प्रकृते पुरुषात् परम्
एवं ध्यायो नित्यं स योगी योगिनाव्यं वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्ते लंबोदराय एकदंताय विघ्नये शिवसुताय श्रीवरदमूर्ते नमो नमः। शारदाताई जोशी। जय श्री कृष्ण दादा। जय श्री कृष्ण ताई। ओ, कॅमेरा ऑन करताय? इथनं म्हणू ना ओम नमस्ते गणपते. हो हो, कॅमेरा ऑन करताय का ताई? हो हो, कॅमेरा ऑन नाही होते. बरं ठीक आहे, घ्या ताई. हा हा, सुरू केलाय. ओम ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं वाम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवं विश्यं शिष्यम् अवपश्चातात् अवपुरस्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्ध्रातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमिष्यति सर्वै जगदिदं त्वयि प्रत्येति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवः स्वरोम् गणादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एततो मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्तरूपं बिन्दुरत्तररूपं नादः सन्धानं संहिता संधिः सैषा गणेश विद्याः गणकऋषिः निश्चत गायत्री छन्दः गणपतिर्देवता ओम गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पांशमकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं दैवै जगत्कारणमच्युतम् आविर्भूतैश्च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनो वरः। नमो व्रातपते नमो गणपते नमः प्रथमपते नमस्ते तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री श्री वरदमूर्ते नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण ताई। ओ स्टार्ट करूं? जी जी दीदी।
ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवतातारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयाः त्वमानन्दमयस्त्वं ब्रह्ममयाः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वजायते सर्वै जगदिदं तत्त्वस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः शैषा गणेश विद्या गणकऋषिः निच्रुत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं रत्नै च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूते च सृष्टियादौ प्रकृते पुरुषात्वरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजान्मां शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय स्तवं चिन्मय त्वामानन्दा नन्दमय स्तवं ब्रह्ममय त्वं सच्चिदा नन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो अनिलो नभः त्वं चत्वारि वाक्पदानि त्वं गणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं
त्वं शक्तित्रयात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार कर्तरः अर्धेन्दुलसितं चारेण रुद्धम् एततं मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शांत रूपम बिंदुरुत्तर रूपम नादसंधानम संहिता संधि सैषा गणेश विद्या गणकृषि निश्रित गायत्री छंदा गणपतिर्देवता ओम गम गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तै चतुर्हस्तं पाशं कुशधारिणम् एक धारिणं हृदय हृदय च वरदं हस्तैर्बिभ्राणं मूषक ध्वजं रक्तलंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनैः देवतैः जगत्कारणम् उच्युतम् आविर्भूतैः च सृष्टियादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय शिववरदमूर्ते नमो नमः। जय श्री कृष्ण भाई। जय श्री ओम कृष्ण दीदी। ओम ओम गणेशाय नमः। ओम नमस्ते गणपते। तुमेव प्रत्यक्ष तत्त्वसि तुमेव केवलं कर्तासि तुमेव केवलं धर्तासि तुमेव केवलं हर्तासि तुमेव सर्वं खलदिवं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतुं बीजं सत्यं बीजं आप्त्वं माम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुजानं शिष्यम् अवपश्चातात् अवपुरुषातात् अव उत्तरातात् अवदक्षिणातात् अवचौधरातात् अवधारातात् सर्वतं मा पाहि पाहि समातात् त्वं वायुमहश्च चिन्मयः त्वं आनन्दमयस्य ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयसि सर्वं जगदिदं त्वत्तत जायते सर्वं जगदिदं त्वत्तस्ति तत्त्वस्ति तिष्ठति सर्वं जगदिदं त्वयि लयं मे सत् त्वं जगदिदं त्वयि लये मे सत्यति सर्वं जगदिदं त्वयि प्रत्ययति त्वं भूमिरूपः नलो नीलो नवः त्वं चत्वारि पदानि त्वं गुणत्रतायतीतः त्वं अवस्थातातयतीतः त्वं देहतातयतीतः त्वं कालतातयतीतः त्वं मूलाधारस्थितंसि नित्यं त्वं शक्तित्रात्मकं त्वं योगिनां ध्यायते नित्यं त्वं ब्रह्मास्त्वं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमास्तं ब्रह्मा भूर्भुवस्व रूपम् गणादिपूर्व मुच्यर्च्ये वर्णितं तदानन्तरम् अनुस्वारः परतरः अर्धेदुलसितं तारणं रुद्धम् एतं मनुष्यरूपम्
ककार पूर्वरूपम् आकार मध्यमरूपम् अनुस्मारश्चन्तरूपम् बिन्दूरतरं रूपम् नानदिक्सन्धिनाम् सहिता सन्धि शेषाय गणेशविद्याय कनकऋषिः इच्छम् इमिच्छन्दं गायत्री छन्दः गणपति देवता ओम गं गणपते नमः। एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकं कुशधारिणं युतं च परदं हस्ते प्रपिराणं मुषकध्वजं रक्तं लम्बोदरं रूपकर्णं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्ते पुष्पेषु पूजितं भक्तानुकम्पिनं देव जगत्कारणं जतम् अभिवृत्ते च षष्ठादे प्रकृते पुरुषात् तत्परम् एवं ध्यायते नित्यं स योगी योगिनं परः। नमः प्रतपते नमः गणपते नमः प्रथमप्रदे नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदते नमो नमः। ओम जय श्री कृष्ण। जय श्री कृष्ण दाई। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वय्वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगविदं तत्त्वो जायते सर्वै जगदिदं तत्त्वस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वर शान्तरूपम् अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं गदं च वरदं हस्तैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पितं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः
नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण। जय श्री कृष्ण ताई. जय श्री ताई मुकणे. व्हिडिओ ऑन करा ताई. हो दिसतंय का? हो दिसतंय. घ्या ताई. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव के सर्वं खल्विदं ब्रह्म. ताई तुम्ही पटकन ओम जाताय का दुसरीकडे? बाहेरच आहे मी बसले तरी पण थांबा एक मिनिट लगेच. ओम नमस्ते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यम्. ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वं त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द नन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्व स्वरं गणादिं पूर्वमुच्चाय वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलिसितं तारेण रुद्धम् एतत्त्वं मनुस्वरूपं गकार पूर्व रूपम अकारो मध्यम रूपम अनुस्वार शांत रूपम बिंदुरुत्तर रूपम नाद संधानम सहिता संधि सैषा गणेश विद्या गणकृषि निश्रुत गायत्री छंदः गणपतिर्देवता ओम गम गणपते नमः. एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्. एकदन्ते चतुर्हस्तं पाशमंकुशधारिणं हृदयवरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमुच्युतम् आविर्भूते सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते लंबोदरकाय दंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः. म्हणू का दादा? हो ताई घ्या. हो दादा. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् पश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात्
अवचोर्ध्वातात् अवाधस्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्ददा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वयि ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निचृत गायत्री छन्दः गणपतिर्देवता ओम गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुर्हस्तं पाशम् अंकुशधारिणं हृदयैर्वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासुसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै कारणमच्युतम् आविर्भूतै च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। 2 मिनिट. घ्या दादा. हो. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं भूतं वच्मि सत्यं वच्मि अत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगददं तत्तो जायते सर्वै जगददं तत्त्वस्तिष्ठति सर्वै जगददं त्वयि लयमेष्यति सर्वै जगददं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः मां योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् अनादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसीतं कारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निःसृद्गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तै चतुर्हस्तं पार्श्वं कुशधारिणं हृदय च वरदं हस्तर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पणै देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवै एवं ध्यायति यो नित्यं स योगी योगिनं वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। 3 मिनिट 3 मिनिटं राहिलेली आहेत.